स्वागतं। संस्कृतभारती न्यास हरियाणा पक्षतः साम्प्रतं बहवः कार्यक्रमाः आरभ्यन्ते। तेषु कार्यक्रमेषु एकः श्रीमद्वाल्मीकिरामायणस्य पारायणरूपेण आरभ्यते। तत्र अस्माकम् एवं चिन्तनमस्ति, शृण्वन्तु तावत् भवन्तः। संस्कृतभारती नित्यं शिक्षणाय समागता तस्मिन्नेव प्रकल्पेऽस्मिन् रामायणमिति नामकम्। तो वाल्मीकेः ग्रन्थमादाय रामायणमिति नामकं जगद्वन्द्यं प्रसिद्धञ्च ह्यादिकाव्यं नुगीयताम्। आत्मोत्कर्षमवाप्नोति संघटनं याति श्रेष्ठतां। राष्ट्रभक्ताः भविष्यन्ति श्रोतारो नात्र संशयः। अत्र एतत् अस्माकं संस्कृतभारती पक्षतः एष पारायणक्रमः अस्माभिः आरभ्यते। तावत् पुनः एकवारं शृण्वन्तु भवन्तः। संस्कृतभारती नित्यं शिक्षणाय समागता तस्मिन्नेव प्रकल्पेऽस्मिन् पारायणो विधीयते। वाल्मीकेः ग्रन्थमादाय रामायणमिति नामकं जगद्वन्द्यं प्रसिद्धञ्च ह्यादिकाव्यं नुगीयताम्। आत्मोत्कर्षमवाप्नोति संघटनं याति श्रेष्ठतां। राष्ट्रभक्ताः भविष्यन्ति श्रोतारो नात्र संशयः इति अस्माकं तावत् पूर्वरङ्गः। अस्मिन् क्रमे अस्माकं संगठनं सर्वे जानन्ति। अस्माकं संस्कृतभारती संगठनस्य लक्ष्यम् एकमेव, पठनं पाठनं, समाज निर्माणं। समाजे संस्कृतं, संस्कृतेन समाजः, समाजेन संस्कृतम् इति धिया अस्माकं संगठनं सर्वेषां कल्याणाय श्रीमद् रामायण पारायण प्रक्रियां साम्प्रतं अस्माकं कार्यक्रमेषु एषः अपि प्रकल्पः अस्ति। अतः एतत् भवतां सर्वेषां समक्षं प्रस्तूयते। अहमस्मि डॉक्टर श्रेयांश द्विवेदी। दायित्वमस्ति उपाध्यक्ष हरियाणा संस्कृत अकादमी, हरियाणा संस्कृतभारती पक्षतः एषः कार्यक्रमः आरभ्यते। भवतां सर्वेषां संस्कृतभारती पक्षतः अभिनन्दनं। साम्प्रतं यः कश्चनपि अस्माकम् आध्यात्मिकः ग्रन्थः भवति, तत्र एका प्रक्रिया भवति। तस्य पाठः, तस्य कथा, प्रवचनं, पारायणं यत् किमपि अस्माभिः क्रियते, तत्र कश्चन एका प्रक्रिया भवति। तदनुगुणं संप्रदाय विशेषेणापि क्रियते। यद्यपि अस्माकं तथा नास्ति, मानवानां समेषां मानवानां कल्याणाय एतत् आदिकाव्यम्। अतः तथा न चिन्तनीयं। तथापि यदि अस्माभिः ग्रन्थस्य पारायणप्रक्रिया विधीयते, तर्हि तत्र सम्प्रदायानामपि तत्र तथा आगच्छेत् चेत् हानिः नास्ति, लाभाय एव। यथा अस्माकं वैष्णवसम्प्रदायः, भवन्तः सर्वे जानन्ति। वैष्णवसम्प्रदायस्य एषः नियमः अस्ति। वैष्णवसम्प्रदायेषु यदा रामायणस्य आरम्भः भवति, तदा एते श्लोकाः तत्र पठ्यन्ते। के सन्ति ते शृण्वन्तु तावत् भवन्तः।
कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिम्। यः पिबन् सततं राम चरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोस्पदीकृतवारीशं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्नि जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना। तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवर चरितं मुनिप्रणीतं दशशिरसश्च वधं निशामव्ययम्। श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदोषम्। आजानुबाहुमरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये
पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे पाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् आख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम् इति पारायणोपक्रमः वैष्णवसम्प्रदायसम्मतम्। इदानीं माध्वसम्प्रदायसम्मतं यत् श्रीमद् वाल्मीकिरामायणस्य पारायणप्रक्रमः तत्र यामः वयं शृण्वन्तु भवन्तः। माध्वसम्प्रदायस्य शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये लक्ष्मीनारायणं वन्दे तद्भक्तप्रवरो हि यः श्रीमदानन्दतीर्थाख्यो गुरुस्तं च नमाम्यहम्। वेदे रामायणे चैव पुराणे भारते तथा आदावन्ते च मध्ये च विष्णुः सर्वत्र गीयते। सर्वविघ्नप्रशमनं सर्वसिद्धिकरं परं सर्वजीवप्रणेतारं वन्दे विजयदं हरिम्। सर्वाभीष्टप्रदं रामं सर्वारिष्टनिवारकं जानकी जानिमनिशं वन्दे मद्गुरुवन्दितम्। अभ्रमं भङ्गरहितम् अजडं विमलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहम्। भवति यदनुभावादेहि मूकोऽपि वाग्मी जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः। सकलवचनचेतो देवता भारती सा मम वचसि विधत्तां सन्निधिं मानसे च। मिथ्यासिद्धान्तदुर्ध्वान्त विध्वंसन विचक्षणः जयातीर्थाख्यतरणिर्भासतां नो हृदम्बरे। चित्रैः पदैश्च गम्भीरैर्वाक्यैर्मानेरखण्डितैः गुरुभावं व्यञ्जयन्ती भाति ओजयतीर्थवाक्। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति पराङ्गतिं। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोस्पदीकृतवारीशं मशकीकृतराक्षसं
रामायण महामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उल्लङ्घ्य सिन्धोः सलिलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदप्राचेतसादासीत् साक्षाद् रामायणात्मना आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामयध्वम् वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम् वन्दे वन्द्यं विधिभवमहेन्द्रादिवृन्दारकेन्द्रैः व्यक्तं व्याप्तं स्वगुणगणतो देशतः कालतश्च धूतावद्यं सुखचितिमवैर्मङ्गलैर्युक्तमङ्गैः सनाथ्यं नो विदधदधिकं ब्रह्मनारायणाख्यम् भूषारत्नं भुवनवलयस्याखिलाश्चर्यरत्नम् लीलारत्नं जलदिदुहितुर्देवतामौलिरत्नम् चिन्तारत्नं जगति भजतां सत्सरोजद्युरत्नं कौसल्याया लसतु मम हृन्मण्डले पुत्ररत्नम् महाव्याकरणाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्त्या हनुमन्तमुपास्महे मुख्यप्राणाय भीमाय नमो यस्य भुजान्तरम् नानावीरसुवर्णानां
निकषास्मायितं वभौ स्वान्तस्थानन्तशय्याय पूर्णज्ञानमहार्णवे उत्तुङ्गवाक्तरङ्गाय मध्वदुग्धाब्धये नमः। वाल्मीकेर्गौ पुनीयान्नो महीधरपदास्त्रया यद्दुग्धमुपजीवन्ति कवयस्तर्णका इव सूक्तिरत्नाकरे रम्ये मूलरामायणार्णवे विहरन्तो महीयांसः प्रीयन्तां गुरवो मम। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। इदानीं स्मार्तसम्प्रदायः तदनुगुणं यद् मङ्गलाचरणं तन्मङ्गलाचरणमपि शृण्वन्तु भवन्तः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननम्। दोर्भिर्युक्ता चतुर्भिस्फटिकमणिमयी मक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भाषा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिम्। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोस्पदीकृतवारीशम् अशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्नि जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं। बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। यः
कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकिर्वदनारविन्द गलितं रामायणाख्यं मधु जन्म व्याधि जरा विपत्ति मरणैरत्यन्तसोपद्रवम् संसारं सविहाय गच्छति पुमान् विष्णो पदं शाश्वतम् तदुपगत समास संधि योगम सममधुरोपनतार्थवाक्यबद्धम् रघुवर चरितं मुनि प्रणीतं दशशिरसश्च वधं निशामयध्वम् वाल्मीकि गिरिशम्भूता रामसागरगामिनी पुनातु भुवनं पुण्या रामायण महानदी श्लोकसार समाकीर्णं सर्गकल्लोलसङ्कुलम् काण्डग्राह महामीनं वन्दे रामायणार्णवम् काण्डग्राह महामीनं वन्दे रामायणार्णवम् वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेद प्राचेतसादासीत् साक्षात् रामायणात्मना वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम् यामे भूमिसुता पुरश्च धनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोर्वायवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलमणिं मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलम् नमोऽस्तु रामाय सलक्ष्मणाय दिव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्र यमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः अनेनैव प्रकारेण संप्रदायानुसारं यन्मङ्गलाचरणं तदिदानीम् अस्माभिः आचरितम् अनन्तरं श्रीरामचन्द्राय नमः श्रीमते रामानुजाय नमः आचार्यं षट्कोपदेशिकमयं प्राचार्य पारम्परीं श्रीमल्लक्ष्मणयोगिवर्य यमुना वास्तव्यनाथादिकान् वाल्मीकिं सह नारदेन मुनिना वाग्देवतावल्लभं सीता लक्ष्मण वायुसून सहितं श्रीरामचन्द्रं भजे पितामहस्यापि पितामहाय प्राचेतसादेशफलप्रदाय श्रीभाष्यकारोत्तमदेशिकाय श्रीशैलपूर्णाय नमो नमस्तात् लक्ष्मीनाथ समारंभां नाथ यामुनिमध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरुपरम्पराम् अनेनैव प्रकारेण अग्रे अस्माकं पारायण उपक्रमः इदानीं सम्पन्नः अग्रे श्रीमद् वाल्मीकि रामायणस्य आरम्भः भगवन्तं प्रार्थयामि जगत्कल्याणाय संस्कृतभारती पक्षतः संस्कृतभारत्याः दायित्वे यः उपाध्यक्षत्वेन
कार्यकर्तृरूपेण च संस्कृत भारती निमित्तं या संस्कृत भारती संगठन संचिन्तितं तस्य संकल्पेन एतत् श्रीमद् वाल्मीकि रामायण पारायणं लोकमंगलाय राष्ट्रमंगलाय संस्कृतस्य प्रतिष्ठार्थं वयम् अस्य पारायणार्थम् उद्यताः। इदानीं श्रीमद् वाल्मीकि रामायणम् आरभ्यते। वाल्मीकि रामायणस्य इदानीं बालकाण्डः, तस्य प्रथमः सर्गः। वाल्मीकि रामायणस्य यः प्रथमः सर्गः, तत्र भूमिकारूपेण विद्यते। बहवः अस्माकं देशे विदेशे ये आचार्याः विद्वांसः सन्ति, ते इममेव सर्गम् आश्रित्य, यतोहि प्रथमः सर्गः यः अस्ति स एव मूलरामायणरूपेणापि प्रसिद्धिं गतः। प्रायः अस्मिन् सर्गे 99 श्लोकाः सन्ति। 99 श्लोकाः सन्ति। अस्य पारायणं प्रायः प्रतिदिनमपि कुर्वन्ति जनाः। स्वाध्यायान् मा प्रमदितव्यम् इति धिया पारायणः अपि कश्चन उत्तमः प्रकल्पः अस्ति। अनेन पारायणेन लोकमङ्गलं स्यात्, अस्माकं संगठनस्यपि तथा सर्वविध कल्याणं भवेत्। अस्माकं संगठनस्य ये कार्यकर्तारः, तेषां परिवारेपि सुख समृद्धि भवेत्। सर्वेषां मनःकामना संसिद्धि। अस्माकं मनःकामना एका एव, अस्माकं राष्ट्रं सुदृढं वैभवपदं यायात् इति अस्मत् जनानाम् एषा कामना वर्तते। तदर्थम् एषः पारायणः इदानीम् आरभ्यते। श्रीमते रामानुजाय नमः। श्री सीतारामचन्द्राभ्यां नमः। श्रीमद् वाल्मीकि रामायणं बालकाण्डः। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। तपस्वाध्यायनिरतं वाग्विदां नारदं तपस्वी परिपृच्छ। तपस्वी कः? वाल्मीकिः नारदमुनिम्। इदानीं नारद वाल्मीकयोः संवादः। तर्हि अत्र अर्थः अस्ति, तपस्या और स्वाध्याय में निरत और बोलने वालों में श्रेष्ठ नारद मुनि जी से वाल्मीकि जी ने पूछा, तपस्वी परिपप्रच्छ। तो अत्र तपस्वी कः अस्ति? वाल्मीकिः। तो कम परिपप्रच्छ मुनिपुंगवं वाग्विदाम्बरं नारदं। कीदृग्नारदं? तपस्वाध्याय निरतं नारदं, मुनिपुंगवं नारदं, वाग्विदां नारदं, वाग्विदां वरं नारदं। तपस्वी वाल्मीकिः मुनिपुंगवं नारदं मुनिपुंगवं परिपप्रच्छ। कः परिपप्रच्छ? तपस्वी वाल्मीकिः। कः परिपप्रच्छ? तपस्वी वाल्मीकिः। कीदृक् वाल्मीकिः तपस्वी अत्र कर्तृरूपेण वर्तते। अर्थात् तो कीदृक् मुनिपुंगवं परिपृच्छ, तो नारदं मुनिपुंगवं नारदं परिपृच्छ, वाग्विदां वरं नारदं परिपप्रच्छ, तपस्वाध्याय निरतं नारदं परिपप्रच्छ। अर्थात तपस्या और स्वाध्याय में निरत और बोलने वालों में श्रेष्ठ श्री नारद मुनि जी से वाल्मीकि जी अत्र
प्रश्नं कृतवान्। तत्र इदानीम् अस्मिन् सर्गे वाल्मीकि नारदयोः संवादः अस्ति। बहु सम्यक्, संस्कृतम् अतीव सरलम्। यदि क्रमः भवति चेत् स्वयमेव आगच्छति, स्फुरति अन्तः। सर्वेषां रक्ते संस्कृतं, हृदये संस्कृतं, मानसे संस्कृतं, परिवारे संस्कृतं, समाजे संस्कृतं, परं तथा अभ्यासः नास्ति। मम निवेदनमस्ति, कृपया ध्यानेन शृण्वन्तु, स्वयमेव अर्थः आगमिष्यति। वाल्मीकिः पृष्टवान्, किं पृष्टवान् वाल्मीकिः? कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान्। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान्। धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः। चारित्रेण च को युक्तः सर्वभूतेषु को हितः। विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः। आत्मवान् कोदितक्रोधो द्युतिमान् कोऽनुसूयकः। कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। सामान्यतया इस समय इस संसार में क्या पूछते हैं वाल्मीकि जी नारद जी से? कहते हैं इस समय इस संसार में गुणवान, वीर्यवान, धर्मज्ञ, कृतज्ञ, कृतज्ञ अर्थात किए हुए उपकार को न भूलने वाला, सत्यवादी, दृढ़ व्रत और अनेक प्रकार के चरित्र करने वाले, प्राणी मात्र के हितैषी, विद्वान, समर्थ, अति दर्शनीय, धैर्यवान, क्रोध को जीतने वाले, तेजस्वी, ईर्ष्या शून्य और युद्ध में क्रुद्ध होने पर देवताओं को भी भयभीत करने वाले। इस समय कौन है, ऐसा कौन है इस संसार में? हे मुनि श्रेष्ठ नारद जी, मुझे बताइए। एतदिच्छाम्यहं श्रोतुम परम कौतूहलं हि मे। महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम। ऐसा कौन है इस संसार में, उसको मैं जानना चाहता हूँ, यह मेरी इच्छा है। श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकिर्नारदो वचः। श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत्। यह सब वाल्मीकि के प्रश्न को सुनकर प्रसन्न चित्त नारद जी बड़े प्रसन्न हुए। विद्वानों की, संतों की यही विशेषता होती है कि प्रश्न करने पर वो प्रसन्नता पूर्वक उसका उत्तर देते हैं। और उत्तर देते हुए क्या वचन बोले, सुनिए। बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः। मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः। इक्ष्वाकुवंश प्रभवो रामो नाम जनैः श्रुतः। नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी। इक्ष्वाकुवंश प्रभवो रामो नाम जनैः श्रुतः। नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिवर्हणः। विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः। महोरस्को महेश्वासो गूढजत्रुररिन्दमः। आजानबाहुः सुशिरा सुललाटः सुविक्रमः। समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान्। पीनवक्षा विशालाक्षो
लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वस्यः समाधिमान् प्रजापतिसमः श्रीमान् धातारिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदांगतत्त्वज्ञो धनुर्वेदे च निश्चितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधु अदीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्रो इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शिनः स च सर्वगुणोपेतः कौशल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः को क्रोधे कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रियं दशरथः ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत्प्रीत्या महीपतिः तस्याभिषेकसंभारान् दृष्ट्वा भार्याथ कैकेयी पूर्वं दत्तवरा देवी वरमेन मयाचत विवासनं च रामस्य भरतस्याभिषेचनम् स सत्यवचनाद् राजा धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथः प्रियं स जगाम वनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचन निर्देशात् कैकेय्या प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहात् विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधू सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च शृङ्गिवेरपुरे सूतं
गंगाकुले व्यसर्जयत्। गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियम्। गुणेन सहितो रामो लक्ष्मणेन च सीतया। ते वनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः। चित्रकूटमनुप्राप्य भारद्वाजस्य शासनात्। रम्यमावसथं कृत्वा रममाणा वने त्रयः। देवगन्धर्वसङ्कासास्तत्र ते न्यवसन् सुखम्। चित्रकूटं गते रामे पुत्रशोकातुरस्तदा। राजा दशरथः स्वर्गम् जगाम विलपन् सुतम्। मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः। नियुज्यमानो राज्याय नैच्छद् राज्यं महाबलः। मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः। नियुज्यमानो राज्याय नैच्छद् राज्यं महाबलः। स जगाम वनं वीरो रामपादप्रसादकः। गत्वा तु सुमहात्मानं रामं सत्यपराक्रमम्। अयाचत् भ्रातरं रामम् आर्यभावपुरस्कृतः। त्वमेव राजा धर्मज्ञ इति रामं वचोब्रवीत्। रामोऽपि परमोदारः सुमुखः सुमहायसाः। न चैच्छत् पितुरादेशात् राज्यं रामो महाबलः। पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः। निवर्तयामास ततो भरतं भरताग्रजः। सकाममनवाप्यैव रामपादाभुपस्पृशन्। नन्दिग्रामे करोद् राज्यं रामागमनकाङ्क्षया। गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः। रामस्तु पुनरालक्ष्य नागरस्य जनस्य च। तत्रागमनमेकाग्र दण्डकान् प्रविवेशः। प्रविश्यतु महारण्यं रामो राजीवलोचनः। विराधं राक्षसं हत्वा सरभङ्गं ददर्शः। सुतीक्ष्णं चाप्यगस्तं च अगस्त्यभ्रातरं तथा। अगस्त्यवचनाच्चैव जग्राहेन्द्रं सरासनं। खड्गं च परमप्रीतस्तूष्णीं चाक्षयसायकौ। वसतस्तस्य रामस्य वने वनचरैः सह। ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसां। स तेषां प्रतिशुश्राव राक्षसानां वधं वने। प्रतिज्ञातश्च रामेण वधः संयतिरक्षसां। ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां। तेन तत्रैव वसता जनस्थाननिवासिनी। विरूपिता शूर्पणखा राक्षसी कामरूपिणी। ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान्। खरं त्रिशिरसं चैव दूषणं चैव राक्षसं। निजघानरणे रामस्तेषां चैव पदानुगान्।
वने तस्मिन् निवसता जनस्थाननिवासिनाम् रक्षसां निहतान्यासन् सहस्राणि चतुर्दश। ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः साहाय्यं वरयामास मारीचं नाम राक्षसं। वार्यमाणस्तु बहुशो मारीचेन स रावणः न विरोधो बलवता क्षमो रावण तेन ते। अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचस्तस्याश्रमपदं तदा। तेन मायाविना दूरो मपबाह्य नृपात्मजौ जहार भार्यां रामस्य गृध्रं हत्वा जटायुषम्। गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं राघव शोकसन्तप्तो विललापाकुलेन्द्रियः। ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषं मार्गमाणो वने सीतां राक्षसं सन्ददर्शः। कबन्धं नाम रूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहुर्ददाह स्वर्गतश्च सः। स चास्य कथयामास सवरीं धर्मचारिणीं श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघवम्। सोऽभ्यगच्छन्महातेजाः सवरीं शत्रुसूदनः सवर्या पूजितः सम्यक् रामो दशरथात्मजः। पम्पातीरे हनुमता संगतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः। सुग्रीवाय च तत्सर्वं संसद्रामो महाबलः आदितस्तद्यथावृत्तं सीतायाश्च विशेषतः। सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण प्रीतश्चैवाग्निसाक्षिकम्। ततो वानरराजेन वैरानुकथनं प्रति रामाया वेदितं सर्वं प्रणयाद्दुःखितेन च। प्रतिज्ञातं च रामेण तदा वालिवधं प्रति वालिनश्च बलं तत्र कथयामास वानरः। सुग्रीवः शङ्कितश्चासीन्नित्यं वीर्येण राघवे राघवप्रत्ययार्थं तु दुन्दुभे कायमुत्तमम्। दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्थि महाबलः। पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनम् बिभेद च पुनः सालान् सप्तैकेन महेशुना। गिरिं रसातलं चैव जनयन् प्रत्ययं तदा ततः प्रोतयनास्तेन विश्वस्तः स महाकपिः। किष्किन्धां रामसहितो जगाम च गुहां तदा। ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गलः। तेन नादेन महता निर्जगाम हरीश्वरः। अनुमान्य तदा तारां सुग्रीवेण समागतः।
निजघान च तत्रैनं सरेणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्थापयामास दिदृक्षुर्जनकात्मजाम् ततो गृध्रस्य वचनात् सम्पातेर्हेतुमान् बली शतयोजन विस्तीर्णं पुप्लुवे लवणार्णवम् तत्र लङ्कां समासाद्य पुरीं रावणपालिताम् ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गताम् निवेदयित्वाभिज्ञानं प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेहीं मर्दयामास तोरणम् पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रि सुतानपि सूरमक्षं च निष्पिष्य ग्रहणं समुपागमत् अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा पैतामहाद्वरात् मर्शयन् राक्षसान् वीरो यन्त्रिणस्तान्यदृच्छया ततो दग्ध्वा पुरीं लङ्कां ऋते सीतां च मैथिलीम् रामाय प्रियमाख्यातुं पुनरायान् महाकपिः सोऽविगम्य महात्मानं कृत्वा रामं प्रदक्षिणं न्यवेदयदमेयात्मा दृष्टासीतेति तत्त्वतः ततः सुग्रीवसहितो गत्वा तीरं महोदधेः समुद्रं क्षोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रः सरितां पतिः समुद्रवचनाच्चैव नलं सेतुमकारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामः सीतामनुप्राप्य परां व्रीडामुपागमत् तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशोज्ज्वलनं सती ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्टः पूजितः सर्वदेवतैः कर्मणा तेन महता त्रैलोक्यं सचराचरम् सदेवर्षिगणं तुष्टं राघवस्य महात्मनः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणम् कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकं रामो हनुमन्तं व्यसर्जयत् पुनराख्यायिकां जल्पन् सुग्रीवो सहितस्तदा पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटां हित्वा भ्रातृभिः
सहितो नघः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् प्रहिष्टमुदितो लोकस्तुष्टः पुष्टः सुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्षो भयवर्जितः न पुत्रमरणं केचित् रक्ष्यन्ति पुरुषा क्वचित् नार्यश्चा विधवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं भयं किंचित् नाप्सु मज्जन्ति जन्तवः न वातजं भयं किंचिन्नापि ज्वरकृतं तथा न चापि क्षुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिता सर्वे यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः गवां कोट्ययुतं दत्त्वा ब्रह्मलोकं गमिष्यति असंख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति 10 वर्षसहस्राणि 10 वर्षशतानि च रामो राज्यमुपाश्रित्वा ब्रह्मलोकं प्रयास्यति इदं पवित्रं पापघ्नं पुण्यं वेदैश्च सम्मितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः सपुत्र पौत्रः सगणः प्रेत्य स्वर्गे महीयते पठन् द्विजो वा वृषभत्वमीयात् स्याच्छत्रियो भूमिपतित्वमीयात् वणिज्जनः पुण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्वमीयात्। इस प्रकार से इस रामायण में जो प्रथम सर्ग बालकांड का है, इसमें 99 श्लोक हैं। 99तमाः अत्र श्लोकाः सन्ति। अयमेव सर्गः वाल्मीकि मूलरामायणम् इति रूपेण उच्यते। अत्र नारदः वाल्मीकिः यदा पृष्टवान् प्रश्नं कृतवान् यत् कोन्वस्मिन् साम्प्रतं लोके संसार में ऐसा कौन है गुणवान कीर्तिमान धर्मज्ञ कृतज्ञ रण क्षेत्र में भी शास्त्र क्षेत्र में भी समाज क्षेत्र में भी सर्वत्र जो एक अपना सत्कार्य करने में निर्बाध पूर्वक एक मर्यादा की स्थापना करने वाला कोई है इस संसार में? इस प्रश्न का उत्तर देते हुए नारद जी ने संपूर्ण रामायण ही इस प्रथम सर्ग के माध्यम से सुना दी है और इसके अंत में फलश्रुति भी दे दी। संपूर्ण रामायण करके ये भी कह दिया भाई असंख्येयम तत्र किमस्ति चातुर्वर्ण्यम च लोकेस्मिन् स्वे स्वे धर्मे नियोक्ष्यति 10 वर्ष सहस्राणि 10 वर्ष शतानि च, और चारों वर्णों के लोगों को अपने अपने वर्णानुसार कर्तव्य पालन में लगा करके तो 10 वर्ष सहस्राणि 10 वर्ष शतानि च, मतलब एक तरह से 11,000 वर्षों तक ऐसा वो दिव्य पुरुष जो आपने पूछना चाहा हे वाल्मीकि, वह दिव्य पुरुष इस प्रकार से कार्य करते हुए ऐसे शुभ कार्य ऐसे धर्म की प्रतिष्ठा मर्यादा की प्रतिष्ठा करते हुए राक्षसों से रहित इस पृथ्वी का ये भूभार पृथ्वी का जो भार है, जब अत्याचार दुराचार पापाचार भ्रष्टाचार बढ़ता है तो पृथ्वी भार से बोझिल होने लगती है। ऐसी पृथ्वी को भार मुक्त करते हुए वो जो महापुरुष जन्म लेंगे, वो जो महापुरुष हैं वो राम हैं, और राम की ये प्रक्रिया सारा रामायण का वर्णन करते हुए अंत में कह दिया
उनका राज्य बहुत ही अच्छा होगा, बहुत ही सब तरह से कोई दुखी नहीं होगा। वो राम राज्य की परिकल्पना है, उसको कहते हुए उन्होंने कह दिया है रामो राज्यमुपासित्वा ब्रह्मलोकम प्रयास्यति। अंत में कहा राज्य करते हुए श्री रामचंद्र जी वैकुंठ लोक जाएंगे। इस पुनीत पाप छुड़ाने वाले पुण्यप्रद रामचरित को जो पढ़ता है वह सब पापों से छूट जाता है, क्योंकि यह पठेद रामचरितम सर्व पापै प्रमुच्यते। क्योंकि इदम पवित्रम पापग्नम पुण्यम वेदैश्च सम्मितम, ये वेदों से सम्मित है, वेदानुसार है सारा। इसलिए ये तदाख्यानम आयुष्यम पठन रामायणम नरः सपुत्र पौत्र सगण प्रेत्य स्वर्ग महीयते। आयु बढ़ाने वाला यह रामायण का पारायण है। इसकी जो कथा को श्रद्धा और भक्ति पूर्वक पढ़ता है वह अंत में अपने समस्त मनोकामनाओं को मनःकामनाओं को प्राप्त करते हुए अंत में सब तरह से वो प्रसिद्ध होता है। इसलिए इसमें चाहे सभी वर्णों के, देखिए इस रामायण में कोई ये नहीं है, इसमें एक आ गया है चाहे इसको क्षत्रिय पढ़े, चाहे वैश्य पढ़े, चाहे शूद्र पढ़े, चाहे ब्राह्मण पढ़े, सबकी उन्नति होती है, सबका अभ्युदय होता है। सर्वेषाम उन्नति ही सर्वेषाम अभ्युदयः। अनेन प्रकारेण अस्माकं अस्मिन् संस्कृत भारती उपक्रमे श्रीमद् वाल्मीकि रामायणस्य श्रीमद् वाल्मीकि रामायणस्य बालकाण्डस्य प्रथमः सर्गः इदानीं सम्पन्नतां याति। सर्वेभ्यो नमो नमः। नमः रामाय सलक्ष्मणाय। लक्ष्मण सहित श्री सीतारामचंद्र जी को नमस्कार करते हुए अस्माकं तावदेवस्ति। जयतु संस्कृतं जयतु भारतं, यदक्षरं पदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां यातु। अस्माकं तावदेव